अथ द्वितीयस्कन्धे तृतीयोऽध्यायः। श्रीशुक उवाच एवमेतन्निगदितं पृष्टवान् यद्भवान् मम नृणां यन्म्रियमाणानां मनुष्येषु मनीषिणां ब्रह्मवर्चसकामस्तो यजेत ब्रह्मणस्पतिम् इन्द्रम् इन्द्रियकामस्तो प्रजाकामः प्रजापतीन् देवीं मायां तु श्रीकामः तेजस्कामो विभावसुं वसुकामो वसून् रुद्रान् वीर्यकामोऽत वीर्यवान् अन्नाद्यकामस्तु अतिथिं स्वर्गकामो अतिथेः सुतान् विश्वान् देवान् राज्यकामः साध्यान् संसाधको विशाम् आयुष्कामो अश्विनौ देवो पुष्टिकाम इलां यजेत् प्रतिष्ठाकामपुरुषो रोदसी लोकमातरौ रूपाभिकामो गन्धर्वान् श्रीकामोऽप्सर ऊर्वशीम् आधिपत्यकामः सर्वेषां यजेद परमेष्टिनम् यज्ञं यजेत्यशस्कामः कोशकामः प्रचेतसं विद्याकामस्तु गिरिशं दाम्पत्यार्थौ मां सतीं धर्मार्थ उत्तमश्लोकं तन्तुं तन्वन् पितॄन् यजेत् रक्षाकामः पुण्यजनान् ओजस्कामो मरुद्गणान् राज्यकामो मनून् देवान् निर्हृदिं त्वपिचरन् यजेत् कामकामो यजेत् सोमम् अकामः पुरुषं परम् अकामः सर्वकामो वा मोक्षकाम उदारधीः तीव्रेण भक्तियोगेन यजेद पुरुषं परम् एतावानेव यजताम् इह निःश्रेयसोदयः भगवती अचलो भावो यद्भागवतसङ्गतः ज्ञानं यदा प्रतिनिवृन्तगुणोर्मिचक्रम् आत्मप्रसाद उदयत्र गुणेष्वसङ्गः कैवल्यसम्मतपदस्वदभक्तियोगः को निर्वृतो हरिकदासु रतिं न कुर्यात्। शौनक उवाच इत्यभिव्याहृतं राजा निशम्य भरतर्षभ किमन्यत् पृष्टवान् भूयो वैयासकिं ऋषिं कविं यदशुश्रूषतां विद्वन् सूतनोर्हसि भाषितुं कदा हरिकथो दर्गाः सदं स्यो सदसि ध्रुवं स वै भगवतो राजा पाण्डवेयो महारथः बालक्रीटनकैक्रीटन् कृष्णक्रीटां याददे वैयासगिश्च भगवान् वासुदेवपरायणः उरुघाय गुणोद्धाराः सदां स्युर्हि समागमे आयुर्हरदि वै पुंसाम् उद्यन्नस्तं च यन्नसौ तस्यर्थे यच्छनो नीत उत्तमश्लोकवार्तया तरवः किं न जीवन्ति वस्त्राः किं न श्वसन्त्युत न खादन्ति न मेहन्ति किं ग्रामे पशवोपरि श्ववेद्वराह उष्ट्रकरैः संसुतपुरुषपशुः न यत्कर्णपदो पदोभेद जादु नाम गदाकृजः बिले पदो बधोः उक्रम विक्रमान्ये न शृण्वत कर्णपुटे नरस्य जिह्वासति धार्धुरिगेव सूत न च उपघाय तुरुगाय घाता भारः परं पट्टकिरीटजुष्टम् अभ्युत्तमाङ्गं ननमेन्मुकुन्दं शावौ करो नो कुरुतः सपर्यां हरेर्लसत्काञ्चन कङ्कणौ वा बाहायिते ते नयने नराणां लिङ्गानि विष्णो न निरीक्षितो ये पादौ नृणां तौ द्रुमजन्मबाजौ क्षेत्राणि नानु व्रजदो हरेर्यौ जीवञ्चवो भागवदाङ्घ्रिरेणुं न जातुमर्त्योऽभिलपेदयस्तु श्रीविष्णुपत्या मनुजस्तुलस्याः श्वसंशवो यस्तु न वेदगन्धम् तदश्मसारं हृदयं भदेदं यद्गृह्यमानैर्हरिनामधेयैः न विक्रियेतात यथा विकारः नेत्रे जलं गात्ररुहेषु हर्षः
हतापि देह्यङ्गमनोनुकूलं प्रभाषसे भागवतप्रधानः यदा हवैयासगिरात्मविद्या विशारतोऽनुपदिं साधुभृष्टः श्रीहरे नमः श्रीहरे नमः श्रीहरये नमः। जय बोलो सद्गुरु महाराज की जय। सर्वत्र गोविंद नाम संकीर्तनम गोविंद।